इयं आकाशवाणी सम्प्रति प्रवाचकः पुनीत त्रिपाठी अथ वार्ताः प्रधानमन्त्री प्रधानमन्त्रिणा नरेन्द्रमोदिना अभिव्यक्तं यत् प्रतियोगिताया अपि च सम्भाविसमस्याया जीवने प्रेरणादायका भवन्ति परञ्च एतादृशी प्रतिस्पर्धा स्वस्था भवेत् असौ छात्रै कथितवान् यत् प्रतिस्पर्धा स्वात्मना भवेत् न तु परात्मना नवदिल्ल्यां ह्य अस्य वर्षस्य परीक्षा पे चर्चा इत्यस्य कार्यक्रमस्य माध्यमेन विद्यालयीय छात्रै शिक्षकै अभिभावकै च सह वार्तावधौ प्रधानमन्त्री प्रावोचत् यत् यदि जीवने समस्या नैव भवतु प्रव जीवनम प्रेरणा रहितम मनोबल रहितम च भवति श्री मोदीना अग्रेकषितम यत् केचन अभिभावकाः स्विय परिचय प्रपत्रस्य यथा स्वकीयस्य बालकस्य अंकपत्रस्य उपमितं कुर्वन्ति अयम् व्यवहारः अनुचितो वर्तते प्रधानमंत्री अवोचत यत् चिंतायुताः बालाः प्रतिकूल परिस्थिति रहिताः भवेयुः यतो हि मानसिक पीडनम जीवनस्य अंगीभूतं भवति विद्यार्थिनां मानसिक पीडा दूरी दूरीकरणे शिक्षकाणां भूमिका महत्त्वपूर्णा भवति असव अग्रे अवदत् यत विद्यार्थी अध्यापकयोः मध्ये संबंधः पाठ्यक्रमः पाठ्यवृत्त इत्युभाभ्यां दूरे भूयात् प्रधानमंत्रीना निगदितं यत् विद्यार्थिनां समस्यानां निवारणं अभिभावकैः शिक्षकैः च प्रधानमन्त्री विद्यार्थिभ्य समुचितस्वास्थ्याय अकथयत् यत् आहार व्यायामश्च आवश्यकौ स्त यतोहि स्वस्थमस्तिष्काय स्वस्थशरीराय आवश्यकता वर्तते अस्मिन् पर्याप्त निद्रापि आवश्यकता वर्तत श्रीमोदिना चर्चितवान् यत् विद्यार्थिन निर्णय कुशला भवेत् यदा भ्रमस्थिति जायते तावत् समाधानार्थं चर्चा आवश्यकी चर्चया सह समस्यात अपि आवश्यकं भवति भावि परीक्षां निध्याय प्रधानमन्त्री समुदीरितवान् यत् छात्रा अत्यधिकं प्रश्नानाम् उत्तराणां लिखिनाभ्यासं कुर्वन्त् यदि अभ्यासो भवति तर्हि परीक्षाकेन्द्रे केन्द्र छात्रा चिन्ताकुला नैव भविष्यन्ति प्रधान प्रधान केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधान भाषितवान् यत् राष्ट्रं य्व प्रतिभागिनां नेतृत्वे एकं विकसितराष्ट्रं भविष्यति अनेन समुदीरितं यत् परीक्षा पे चर्चा इति कार्यक्रम जन क्रान्तित्वेन जाता प्रवर्तन निदेशालयस्य दलमेकं बिहारराज्ये भूमि विनियम वृत्यवसर प्रवञ्चनायां राष्ट्रिय जनता दलस्य प्रमुखेन लालू प्रसादेन परिप्रेक्षां विहितवान्

केंद्रीयान वेशना भूमि विनिमय प्रत्यय व सरह प्रकरणे आरोप पत्रमेकम समाविष्टम् प्रवर्तन निदेशालयः अस्य आरोप पत्रस्य आधारे धन शोधन प्रकरणस्य निरीक्षण विदधाति ज्ञातव्यम् अस्ति इम प्रवन्जनात् चतुराधिका द्विशताशतमा वर्षतः नवाधिका द्विशताशता वर्षम् यावत् � अस्मिन् अवधौ लालू प्रसाद यादव संयुक्त प्रगतिशील गठबन्धनस्य प्रशासने रेलमन्त्रि आसीत संसद बृहद् वित्तीयसंकल्पना सत्रात् पूर्व सर्वकारेण उभयो सदनयो कार्याचरणं सुचारुरीत्या सम्पादनाय अद्य सर्वदलीयोपवेशनं समाहतम् ध्येयं यत् सत्रं श्व आरभ्य फरवरीमासस्य नवम दिनांकं यावत् प्रचलिष्यति केंद्रीय मंत्री प्रहलाद जोशी नवदिल्ली लोकसभा राज्यसभा राजनीतिक दलाना नेतृभि समं उपवेशनं करिष्यति इति वार्ता हा।